द्वादशस्कन्धः अथ दशमोऽध्यायः 10th chapter रागं नादनामक्रिया सूत उवाच स एवम् भूयेदं नारायण विनिर्मितम् वैभवं योगमायाया तमेव शरणं ययो मार्कण्डेय उवाच प्रपन्नः अस्मि अङ्घ्रिमूलं ते प्रपन्नाभयदं मरे यन्माययापि विबुधा मुह्यन्ति ज्ञानकाशया सूत उवाच तमेवं निभृतात्मानं वृषेण दिवि पर्यटन् रुद्राज्ञा भगवान् रुद्रः ददर्श स्वगणैर्वृतः अतो मातं ऋषिं वीक्ष्य गिरिशं समभाषत पश्येमं भगवन् विप्रं निभृतात्मेन्द्रियाश्रयम् निभृतो दजुषव्रातं वातापायेयतार्णवम् कुर्वस्य तमसः साक्षात् संसिद्धिं सिद्धिदो भवान् श्रीभगवानुवाच नैवे चत्याशिषक्वापि ब्रह्मर्षि मोक्षमप्युत भक्तिं परां भगवते लब्धवान् पुरुषे व्यये अतापि संवदिष्यामः भवान्येतेन साधुना अयं हि परमो लाभः विनां साधु समागमः सूत उवाच इत्युक्त्वा तमुपेयाय भगवान् च सतां गतिः ईशानः सर्वविद्यानाम् ईश्वरः सर्वदेहिनां तयोः आगमनं साक्षात् ईशयोर्जगदात्मनोः न वेद रुद्धति वृत्तिः आत्मानं विश्वमेव च भगवान् तदभिज्ञाय गिरीशो योगमायया आविशत्तदगुहाकाशं वायुः छिद्रं निवेश्वरः आत्मनि अपि शिवं प्राप्तं तटित्पिङ्गजटाधरं यक्षं दशभुजं पाशम् उद्यन्तमिव भास्वरं व्याघ्रजन्माम्बरधरं शूलखट्वाङ्गजन्मभिः अक्षमालाडमरुक कपालासिधनुः सह बिभ्राणं सहसा भातं विचक्ष्य हृदि विस्मितः किमिदं कुत एवेति समाधेर्निरतो मुनिः नेत्रे उन्मील्य ददृशे सगनं सोमयागतम् रुद्रं तिलोकैकगुरुं ननाम शिरसा मुनिः तस्मै सपर्यां व्यददात् सगनाय सहोमया स्वागतासनपादार्घ्य गन्धस्वग्धूपदीपकैः आहजात्मानुभावेन पूर्णकामस्य ते विभो करवाम किमीशानयेनेदं निर्वृतं जगत् नमः शिवाय शान्ताय सत्त्वाय प्रमृडाय च रजोषसेऽपि अघोराय नमस्तुभ्यं तमोजुषे सूत उवाच एवं स्तुतस्त भगवानादिदेव स्तुतां गतिः परितुष्टः प्रसन्नात्मा प्रहसंस्तम् अभाषत श्रीभगवानुवाच वरं वृणीष्व नः कामं वरदेशा वयं त्रयः अमोघं दर्शनं येषामर्त्यो यद्विन्दते पृतं ब्राह्मणा साधवशान्ता निस्सङ्गा भूतवत्सलाः एकान्तभक्तास्मासु निर्वैराः समदर्शिनः सलोकालोकपालान्तान् वन्दन्ति अर्चन्त्युपासते अहं च भगवान् ब्रह्मा स्वयं च हरिरीश्वरः न ते वै अच्युते च विराम् अन्वपि चक्षते न आत्मनश्च जनस्यापि तद्युष्मान् वयमीमहि न ह्यं मयानि तीर्थानि तद्युष्मान् वयमीमहि न ह्यं मयानि तीर्थानि न देवाः चेतनोज्झिताः ते पुनन्त्युरुकालेन यूयं दर्शनमात्रतः ब्राह्मणेभ्यो नमस्यामः योऽस्मद्रूपं त्रिगीमयं बिभ्रत्यात्मसमाधान तपस्वाध्याय संयमैः श्रवणा दर्शनाद्वापि महापातकिनोऽपि वः शुद्धेरन्नद्यश्चापि किमु सम्भाषणादिभिः सूत उवाच इति चन्द्रलामस्य धर्मगित्योपबृंहितं वचोऽमृतायनं ऋषिः नातृप्यत्कर्णयोः पिबन् सचिरं मायाविष्टोः भ्रामितः कश्चितो वृषम् शिववागमृतध्वस्त क्लेशपुञ्जस्तम् अब्रवीत् ऋषिरुवाच अहो ईश्वर लीलोऽयं दुर्विभाव्या शरीरिणां
यन्नं मन्तीषितव्यानि स्तुवन्ति जगदीश्वराः धर्मं ग्राहयितुं प्रायः प्रवक्तारश्च देहिनाम् आचरन्ति अनुमोदन्ते क्रियमाणं स्तुवन्ति च नैतावता भगवतः स्वमायामयवृत्तिभिः न दुष्येतानुभावस्तैः मायिनः कुहकं यथा सृष्ट्वेदं मनसा विश्वम् आत्मनानुप्रविश्य यः सृष्ट्वेदं मनसा विश्वम् आत्मनानुप्रविश्य यः गुणे कुर्वद्भिराबादि कर्तेव स्पष्टदृग्यता तस्मै नमो भगवते त्रिगुणाय गुणात्मने केवलाय अद्वितीयाय गुरवे ब्रह्ममूर्तये कं वृणेनु परं भूमन्वरं तद्वरदर्शनात् यद्दर्शनात् पूर्णकामः सत्यकामः पुमान् भवेत् परमेकं वृणीतापि पूर्णात् कामाविवर्षणात् भगवती अच्युतां भक्तिं तत्परेषु तथा त्वयि सूत उवाच इत्यर्चितो विष्णुतश्च मुनिना सुक्तया गिरा तमाह भगवान् शर्वः शर्वया चाभिनन्दितः कामो महर्षे सर्वोऽयं भक्तिमान् स्तुं अधोक्षजे आकल्पान्ताद् यशः पुण्यं अजरां मरता तथा ज्ञानं त्रैकालिकं ब्रह्मन् विज्ञानं च विरक्तिमत् ब्रह्मवर्चस्विनो भूयात् पुराणाचार्यतास्तु ते सूत उवाच एवं वरान् समुनये दत्त्वा गात्रक्ष ईश्वरः देव्येतत्कर्म कथयन् अनुभूतं पुरा मुनः सोऽपि अवाप्तमायो महायोग महिमा भार्गवोत्तमः विचरति अधुनाप्यर्धा हरो एकान्ततां गतः अनुर्वन्निदमेतत्ते मार्कण्डेयस्य धीमतः अनुभूतं भगवतः महावैभवमद्भुतम् एतत् केचित् अविद्वांसः माया संस्कृतिमत्मनः अनाद्यावर्तितं नृणां कादाचित्कं प्रचक्षते य एवमेतदृगुवर्यवर्णितं तथाङ्गपाणेः अनुभावभावितं संश्रावये संशृणुयात् तावुभौ तयोर्न कर्माशय संस्कृतिर्भवेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे दशमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।